इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका लता। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी अद्य नवदिल्ल्यां ब्रिटेन प्रधानमन्त्रिणा सह द्विपक्षीय वार्ताः कृतवान्। प्रधानमन्त्री उक्तवान् यत् भारत ब्रिटेनेति देशद्वयम् ऐषमः वर्षान्तं यावत् मुक्त व्यापार सन्धेः निर्णयं कृतवत्। प्रधानमन्त्री नरेन्द्रमोदी हिन्द प्रशान्त महासागरीय क्षेत्रे ब्रिटेन देशेन विहितस्य सहभागात्मक उपक्रम परस्य निर्णयस्य स्वागतं कृतवान्। भारतस्य राष्ट्रिय हाइड्रोजन अभियाने भागग्रहणाय आमन्त्रितवान्। वित्तमन्त्री निर्मला सीतारमन वर्या अद्य वाशिंगटन नगरे एक्सचेंजर डिलाइट फेडेक्स मास्टरकार्ड समवायानां प्रमुखाधिकारिणः मिलितवती। रक्षामन्त्री राजनाथ सिंहः प्रावोचत् यत् डेफ कनेक्ट इत्येतस्य द्वितीयं चरणं भारतीय रक्षा स्टार्टअप इत्येतस्य विकासस्य उत्सवः अस्ति। जम्मू कश्मीरस्य सुंजवान छावनी क्षेत्रे अद्य प्रातः सुरक्षाबलैः साकं संघर्षे द्वौ आतंकवादिनौ व्यापादितौ। अपि च अद्य देशः पृथ्वी दिवसम् आमानयति। प्रधानमन्त्री प्रोक्तवान् यत् पृथ्वी दिवसः भूमिं प्रति आभार व्यक्तेः अवसरः अस्ति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु। अनवधानतां नैव आचरन्तु। सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु। सामाजिकदूरतां पालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी अद्य उक्तवान् यत् भारत ब्रिटेनेति देशद्वयम् ऐषमः वर्षान्तं यावत् मुक्त व्यापार सन्धेः निर्णयं कृतवत्। प्रधानमन्त्री नवदिल्ल्यां ब्रिटेन प्रधानमन्त्रिणा बोरिस जॉनसन इत्यनेन सह द्विपक्षीय वार्तायाः अनन्तरं एकं संयुक्त वार्ताहर सम्मेलनं सम्बोधयति स्म। श्रीमोदी कथितवान् यत् मुक्त व्यापार विषये प्रचल्यमानायां कार्यनीतौ प्रगतिः जायमाना अस्ति। देशद्वयेन द्विपक्षीय सम्बन्धानां दृढीकरणाय प्रारूपस्य 20-30 इत्याख्यस्य सज्जता क्रियते। श्रीमोदी उक्तवान् यत् मन्त्रणावधौ प्रगतेः समीक्षा अपि विहिता। भविष्यम् उद्दिश्य कतिपय लक्ष्याणि अपि निर्धारितानि। भारते प्रवर्तमानायाः व्यापक परिष्कार आधारभूत संरचनायाः आधुनिकीकरणस्य योजनायाः अथ राष्ट्रिय आधारभूत संरचना पम्प प्रणाल्याः अपि चर्चा विहिता। अत्रान्तरे ब्रिटेन देशस्य समवायानां भारते निवेशपरकः निर्णयः प्रधानमन्त्रिणा स्वागतीकृतः। अवधेयं यत् ब्रिटेन प्रधानमन्त्री द्विदिवसीयां निजयात्राम् उद्दिश्य गतदिने भारतं सम्प्राप्तः आसीत्। अद्य प्रातः राष्ट्रपति भवने तदीयः औपचारिकः स्वागत समारोहः सम्पादितः। वार्ताहर सम्मेलने बोरिस जॉनसन इत्यनेन कालोयं द्वयोः देशयोः मैत्रीपूर्ण सम्बन्धानां कृते महत्शुभंकरः प्रतिपादितः। बोरिस जॉनसन उक्तवान् यत् द्विपक्षीयाः सम्बन्धाः पूर्वं न कदापि अपेक्षया सुदृढाः आसन्। अनन्तरं जॉनसन राजघट्टे गतवान् अथ महात्मगान्धिनः समाधौ माल्यार्पणं कृतवान्। विदेशमन्त्री डॉ एस जयशंकरः अपि बोरिस जॉनसन इत्यमुं मिलितवान्। प्रधानमन्त्री नरेन्द्रमोदी हिन्द प्रशान्त महासागरीय क्षेत्रे ब्रिटेन देशेन विहितस्य सहभागात्मक उपक्रम परस्य निर्णयस्य स्वागतं कृतवान्। सहैव भारतस्य राष्ट्रिय हाइड्रोजन अभियाने भागग्रहणाय आमन्त्रितवान्। युगपदेव उभयोः देशयोः नेतारौ जलवायु ऊर्जा क्षेत्रे सहभागिता परस्य निर्णयस्य स्वागतं कृतवन्तौ। उभौ नेतारौ क्षेत्रीयस्तरे वैश्विकस्तरे च प्रचल्यमानासु घटनासु व्यापकीं चर्चां विहितवन्तौ। श्रीमोदी चर्चायाः समये युक्रेन देशे तात्कालिक संघर्ष विराम समस्यायाः समाधानाय कूटनीतेः समाश्रयणे बलं प्रदत्तवान्। वित्तमन्त्री पदासीना निर्मला सीतारमन वर्या अद्य वाशिंगटन नगरे एक्सचेंजर
एक्सेंचर डिलाइट फेडेक्स मास्टरकार्ड समवायानां प्रमुखाधिकारिणः मिलितवती। अत्रांतरे भारते आरएनडी केन्द्राणां स्थापना कौशल विकासस्य प्रशिक्षण सन्निभाः नैके विषयाः चर्चिताः। वित्तमन्त्रिणा सह समाचरिते मन्त्रणावधौ मल्टीनेशनल आईटी कम्पनी एक्सेंचर इति समवायस्य प्रमुख कार्यकार्यधिकारी पदासीना जुली स्वीट भारतस्य कार्यजातं प्रशंसितवती। संस्कृतवार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय गृहमन्त्रिणा अमितशाहेन प्रोक्तं यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः परिकल्पनानुसारं स्मार्ट पुलिसिंग इत्यस्मै प्रबन्धनाय सर्वेषां राज्यानां आरक्षिप्रणाल्याः मध्ये समन्वयस्य सहयोगस्य च आवश्यकता वर्तते। अमितशाह अद्य भोपाले केन्द्रीय आरक्षि प्रशिक्षण अकादम्याम् आरक्षि अनुसन्धान विकास अभिकरणस्य तत्वावधाने आयोजितम् अष्टचत्वारिंशत्तमम् अखिल भारतीय आरक्षि कांग्रेस सम्मेलनं सम्बोधयति स्म। रक्षामन्त्री राजनाथ सिंहः प्रावोचत् यत् डेफ कनेक्ट इत्येतस्य द्वितीयं चरणं भारतीय रक्षा स्टार्टअप इत्येतस्य विकासस्य उत्सवत्वेन अस्ति। सहैव इदं द्वितीयं चरणं रक्षामन्त्रालयस्य पदक्रमस्य रक्षा उत्कृष्टता नवाचारस्य च सफलतां प्रदर्शयति। श्रीसिंहः कथितवान् यत् रक्षा उत्कृष्टता नवाचारैः साम्प्रतं यावत् प्रौद्योगिकीनां विकासाय प्रसंस्करणाय च साहाय्यं प्रदत्तम्। अवधेयं वर्तते यत् अद्य नवदिल्ल्यां डेफ कनेक्ट इत्येतस्य उद्घाटन समारोहे रक्षामन्त्री डिफेंस इंडिया स्टार्टअप चैलेंज इत्येतस्य तन्त्रमाध्यमस्यापि उद्घाटनं विहितवान्। भारते साम्प्रतं यावत् षड्विंशति लक्षाधिक सप्ताशीत्युत्तर शतं कोटितः अपि अधिकेभ्यः लाभार्थिभ्यः कोरोना सूच्यौषधं प्रदत्तम्। स्वास्थ्य मन्त्रालयस्य अनुसारं देशे साम्प्रतं सक्रिय प्रकरणानां संख्या एकचत्वारिंशदुत्तर द्विशताधिक चतुर्दश सहस्रमिता अस्ति। स्वस्थतामितिः च 98.75% वर्तते। केन्द्रशासित प्रदेशस्य जम्मूकश्मीरस्य सुंजवान छावनी क्षेत्रे अद्य प्रातः सुरक्षाबलैः साकं संघर्षे द्वौ आतंकवादिनौ व्यापादितौ। अस्मिन् संघर्षे केन्द्रीय औद्योगिक सुरक्षाबलस्य एकः सहायक उपनिरीक्षकः वीरगतिं प्राप्तवान्। अथ सप्त सुरक्षाकर्मिणः व्रणिताः जाताः। जम्मू संभागस्य अपर आरक्षि महानिदेशकः मुकेश सिंहः सूचितवान् यत् सुंजवान क्षेत्रे आतंकवादिनाम् उपस्थितेः सूचनानन्तरं अन्वेषणाभियानं तत्र समारब्धम् आसीत्। तत्र सहसा एव आतंकवादिभिः सुरक्षाबलेषु आक्रमणं प्रारब्धम्। गतदिने अफगानिस्ताने चतुर्षु विभिन्नेषु क्षेत्रेषु विस्फोटाक्रमणानि दुरापादितानि। अत्र एकत्रिंशत् जनाः मृताः, अन्ये 87 जनाः च व्रणिताः जाताः। स्थानीय अधिकारिणाम् अनुसारं प्रथमं आक्रमणं मजारे शरीफ इत्यत्र शिया मस्जिदं निकषा दुरापादितम्। इस्लामिक स्टेट ग्रुप इति समूहेन आक्रमणस्य उत्तरदायित्वम् अंगीकृतम्। अद्य देशः पृथ्वी दिवसम् आमानयति। पर्यावरण संरक्षणं प्रति सञ्चेतनां संवर्धयितुं सम्पूर्णे विश्वे अयं दिवसः पृथ्वी दिवसत्वेन परिपाल्यते। अस्मिन् अवसरे उपराष्ट्रपतिः एम वेंकैया नायडूः पर्यावरण संरक्षणाय जनान् समाहूतवान्। सः उक्तवान् यत् अस्य वर्षस्य पृथ्वी दिवसस्य विषयः इन्वेस्ट इन आवर प्लैनेट इति अस्ति। प्रधानमन्त्री उक्तवान् यत् पृथ्वी दिवसः भूमिं प्रति आभार अभिव्यक्तेः अवसरः अस्ति। अन्ते मुख्यवार्ताः पुनरेकवारं श्रूयन्ताम्। प्रधानमन्त्री नरेन्द्रमोदी अद्य नवदिल्ल्यां ब्रिटेन प्रधानमन्त्रिणा सह द्विपक्षीय वार्ताः कृतवान्। प्रधानमन्त्री नरेन्द्रमोदी हिन्द प्रशान्त महासागरीय क्षेत्रे ब्रिटेन देशेन विहितस्य सहभागात्मक उपक्रम परस्य निर्णयस्य स्वागतं कृतवान्। इति वार्ताः।